पठामि संस्कृतं नित्यं वदामि संस्कृतं सदा ध्यायामि संस्कृतं सम्यक् वन्दे संस्कृतमातरम् संस्कृतस्य प्रसाराय नैजं सर्वं ददाम्यहम् संस्कृतस्य सदा भक्तो वन्दे संस्कृतमातरम् संस्कृतस्य कृते जीवन् संस्कृतस्य कृते यजन् आत्मानम् आहुतं मन्ये वन्दे संस्कृतमातरम्। गीता ध्यान श्लोका। ॐ पार्थाय प्रतिबोधितां भगवता नारायणेन स्वयं व्यासेन ग्रथितां पुराणमुनिना मध्ये महाभारतम् अद्वैतामृतवर्षिणीं भगवतीम् अष्टादशाध्यायिनीम् अम्ब त्वामनुसन्दधामि भगवद्गीते भवद्वेषिणीम् नमोऽस्तु ते व्यासविशालबुद्धे फुल्लारविन्दायतपत्रनेत्र येन त्वया भारततैलपूर्णः प्रज्वालितो ज्ञानमयप्रदीपः प्रपन्नपारिजाताय स्तोत्रवेत्रैकपाणये ज्ञानमुद्राय कृष्णाय गीतामृतदुहे नमः। वसुदेवसुतं देवं कंसचानूरमर्दनं देवकी परमानन्दं कृष्णं वन्दे जगद्गुरुं भीष्मद्रोणतटा जयद्रथजला गान्धारनीलोत्पला शल्याग्राहवति कृपेण वहनी कर्णेन वेलाकुला अश्वत्थामविकर्णघोरमकरा दुर्योधनावर्तिनी सोत्तीर्णा खलु पाण्डवैरननदी कैवर्तकः केशवः पाराशर्यवचः सरोजममलं गीतार्थगन्धोत्कटं नानाख्यानककेसरं हरिकथा सम्बोधनाबोधितं लोके सज्जनः षट्पदैरहरः पेपीयमानं मुदा भूयात् भारतपङ्कजं कलिमल प्रध्वंसिनः श्रेयसे मूकं करोति वाचालं पङ्गुं लङ्घयते गिरिं यत्कृपातमहं वन्दे परमानन्दमाधवम्। अथ गीता महात्म्यम्। गीतास्त्रमिदं पुण्यं यः पठेत् प्रयतः पुमान् विष्णोः पदमवाप्नोति भयशोकविवर्जितः गीताध्ययनशीलस्य प्राणायां परस्य च नैव सन्ति हि पापानि पूर्वजन्मकृतानि च मलनिर्मोचनं पुंसां जलस्नानं दिने दिने सकृद्गीताम्बसि स्नानं संसारमलनाशनं गीतासु गीता कर्तव्या किमन्यैः शास्त्रविस्तरैः या स्वयं पद्मनाभस्य मुखपद्माद्विनिश्रुता भारतामृतसर्वस्वं विष्णोर्वक्त्राद्विनिश्रुतं गीता गङ्गोदकं पीत्वा पुनर्जन्म न विद्यते सर्वोपनिषदो गावो दोग्धा गोपालनन्दनः पार्थो वत्स सुधीर्भोक्ता दुग्धं गीतामृतं महत् एकं शास्त्रं देवकी पुत्रगीतम् एको देवो देवकी पुत्र एव एको मन्त्रस्तस्य नामानि यानि कर्माप्येकं तस्य देवस्य सेवा। अथ ध्यानम्। शान्ताकारं भुजगशयनं पद्मनाभं सुरेशं विश्वाधारं गगनसदृशं मेघवर्णं शुभाङ्गं लक्ष्मीकान्तं कमलनयनं योगिभृत्यानगम्यं वन्दे विष्णुभवहरं सर्वलोकैकनाथं यं ब्रह्मा वरुणेन्द्ररुद्रमरुतः स्तुन्वन्ति दिव्यैः स्तवैः वेदैः
पदक्रमोपनिषदैर्गायन्ति यं सामगाः ध्यानावस्थितः तद्गतेन मनसा पश्यन्ति यं योगिनो यस्यान्तं न विदुः सुरासुरगुणाः देवाय तस्मै नमः। धन्यवादः महोदय। उत्तमम्। इदानीं वस्तुतः अद्य किं पुनरावर्तनं करणीयमिति मनसि अस्ति। किमित्युक्ते गतसप्ताहे मया रेकार्डिङ्ग् तस्य आरम्भः कृतः मया, परन्तु 15 निमेषेभ्यः मम सङ्गणके काचित् समस्या उत्पन्ना, सङ्गणकः स्थगितः एव। अनन्तरम् अहं मोबैल् द्वारा तत्र आगतवान्, वर्गे पाठितवान् अपि, परन्तु रेकार्डिङ्ग् न अभवत्। अतः अद्य केवलं तस्य पुनरावर्तनम् इति भवति, किञ्चित् अग्रे अपि पाठयिष्यामि। तर्हि यदि जामितः इत्युक्ते बोर् भवन्ति चेत् क्षम्यताम्। न भविष्यति। चिन्ता मास्तु, धन्यवादः। अस्तु, इदानीम् अहं स्क्रीन् शेर् करोमि। गतसप्ताहे मया प्रथमा पीठिका पाठिता, तत्र किञ्चित् पुनरावर्तनम् अत्र भवति। सवर्णग्रहणं मया यत् वर्णमातृका तत्र प्रथमायां पीठिकायां दर्शिता आसीत्, तत्रत्यः वर्णाः अत्र एव ये अस्ति, ह्रस्वस्वराः, दीर्घस्वराः, प्लुतस्वराः एतादृशः अस्ति। इदानीं किं भवति, ह्रस्व अ, दीर्घ आ, प्लुतः आ, एतेषां सर्वेषां माहेश्वरसूत्रेषु केवलम् अ इति स्वीक्रियते। इत्युक्ते माहेश्वरसूत्रेषु गणना केवलम् अ इत्युक्ते अ आ ऐ मीन् दीर्घ। अनन्तरं माहेश्वरसूत्रेषु यत्र इ अस्ति तस्य अर्थः इ ई ई, उकारस्य अर्थः उ उ ऊ, तथैव ऋकारस्य तत्र माहेश्वरसूत्रे अहं दर्शयामि। माहेश्वरसूत्रेषु पश्यतु, तत्र प्रथमं सूत्रमस्ति अ इ उण्। तत्र अकारस्य अर्थः अ आ आ, ईकारस्य अर्थः इ ई ई, एवं ऋकारस्य अर्थः ऋ। तत् पुनः तत्र गच्छामि। ऋकारस्य अर्थः ह्रस्वऋकाराः, दीर्घऋकाराः, प्लुतऋकाराः। तथैव यदस्ति तस्य दीर्घः नास्ति, केवलं ह्रस्वः प्लुतः अस्ति संस्कृतभाषायां। तस्य एक एव तत्र वर्णः दत्तः अस्ति, ल् इति। तथैव ए तत्र केवलम् ए लिखितमस्ति। ऐ ओ ओ ओ, औ औ औ केवलम्। अनन्तरं अहं तत्र गतसप्ताहे तत्पूर्वं पाठितवान्। कु इत्युक्ते कवर्गव्यञ्जनानि, क ख ग घ ग। चु इत्युक्ते च छ ज झ य। टु इत्युक्ते ट ठ ड ढ ण। तु इत्युक्ते त थ द ध न। पु इत्युक्ते प फ ब भ म। एतद् यदहं वदामि फ, तत्र अकारः अपि अस्ति। अकारं वर्जयित्वा यत् व्यञ्जनम् अवशिष्यते तदेव तत्र ग्रहणं करणीयं तस्य। अनन्तरम् एतदपि मया दर्शितं, संहिता किमस्ति,
सन्धि कदा भवति यदा वर्णानाम् अव्यवहितत्वम् अत्यन्तं सामीप्यमस्ति तस्य नाम सन्निकर्षः अथवा संहिता। सन्धि कदा भवति यदा संहिता यदा भवति तत्र यदा नियमाः सन्ति तर्हि कोऽपि वर्णविकारः भवति तस्य नाम सन्धिः। एतद् वर्णकार्यमस्ति न तु पदकार्यं। मया कानिचन उदाहरणानि अपि अत्र दर्शितानि। उमा प्लस् ईशः इति उमेशः। वर्णविकारः किं किं भवितुमर्हति? आदेशः, आगमः। आदेशः इत्युक्ते पूर्वस्थितान् वर्णान् अपसार्य अन्यः वर्णः तत्र आगच्छति। आगमः इत्युक्ते पूर्वस्थितान् वर्णान् न अपसार्य, अतः सा मित्रवत् इति उच्यते। आदेशः शत्रुवत्, सा पूर्ववर्णान् मारयति, स्वयं तत्र तिष्ठति। लोपः इत्युक्ते वर्णस्य अदर्शनं। प्रकृतिभावः इत्युक्ते सन्धेः अवकाशः अस्ति परन्तु सन्धिः न भवति। कोऽपि नियमः अस्ति तत्र, वयम् अग्रे पश्यामः। अनन्तरं संहिता कदा करणीया? संहिता एकपदे नित्या नित्या धातु उपसर्गयोः नित्या समासे वाक्ये तु सा विवक्षाम् अपेक्षते। वाक्ये इत्युक्ते यत्र पदद्वयमस्ति, शब्द न पद इत्युक्ते सुबन्तं तिङन्तं भिन्नं भिन्नं पदमस्ति, तेषां समासः अपि नास्ति। तदा यदि वक्ता इच्छति तर्हि सः सन्धिं कर्तुं शक्नोति, न इच्छति चेत् तस्य इच्छा। किं किञ्चित् उच्चैः वदतु। अस्तु। अनन्तरं सन्धिप्रकारः मया लिखिता। अत्र पूर्ववर्णः कीदृशः भवितुमर्हति? स्वरः परवर्णः, पूर्ववर्णः स्वरः परवर्णः स्वरः, तर्हि सः स्वरसन्धिः इति उच्यते। पूर्ववर्णः स्वरः अनन्तरं व्यञ्जनमस्ति चेत् कोऽपि सन्धिः न भवति। पूर्ववर्णः व्यञ्जनमस्ति, परवर्णः स्वरः अस्ति, तर्हि व्यञ्जनसन्धिः भवितुमर्हति। पूर्ववर्णः महोदय मया न श्रूयते। कृपया म्यूट् करोतु। यदि किमपि प्रष्टुम् इच्छन्ति चेत् उच्चैः वदतु। हरि ओम्। श्रद्धा भगिनी कृपया म्यूट। कृपया सर्वे म्यूट् कुर्वन्तु। पूर्ववर्णः व्यञ्जनं, परवर्णः अपि व्यञ्जनमस्ति चेत् व्यञ्जनसन्धिः भवति। पूर्ववर्णः स्वरात् परं विसर्गः, परवर्णः स्वरः, तर्हि अथवा विसर्गात् परं व्यञ्जनं, तर्हि विसर्गसन्धिः भवति। एतत् पर्यन्तं अस्माभिः पठितं गतसमये। अनन्तरं माहेश्वरसूत्राणि यदा मया दर्शितानि तत्र मया एकः दोषः कृतः आसीत्। कृपया तं दोषं निवार्य पुनः भवतां समीपे यदस्ति तत्र लिखतु। नृत्तावसाने नटराजराजो ननादढक्कां, मया तत्र निनाद इति लिखितमासीत्। कृपया तत् शुद्धीकरोतु। मम दोषः, क्षम्यताम्। नृत्तावसाने नटराजराजो ननादढक्कां नवपञ्चवारम् उद्धर्तु कामक् सनकादिसिद्धान् एतद्विमर्शे शिवसूत्रजालम्। अत्र कृपया म्यूट् करोतु श्रद्धा भगिनी। तर्हि किं भवति? अहं गतसमये उक्तवान्, ये रक्तवर्णा
रक्तवर्णेन दर्शिताः वर्णाः सन्ति, तेषाम् इत् इति संज्ञा अस्ति, तेषाम् इदानीम् एडिट् करणीयं तत्सर्वम्। अस्तु, दर्शयामि पुनः। ओके, अस्तु। दृश्यते वा इदानीम्? अस्तु। आम् आं दृश्यते। अहं प्रत्याहारविषये अपि उक्तवान् यत् यत्र ये कृष्णवर्णीयाः वर्णाः सन्ति तेषु कोऽपि एकः चयनीयः, अनन्तरं तस्य अग्रे कोऽपि रक्तवर्णीयः वर्णाः सन्ति सः चयनीयः, अनन्तरं तेषां नाम यथा एक्स् वाय्, तर्हि एक्स् वाय् इत्युक्ते एक्स् तः आरभ्य वाय् तस्य पूर्वं यत् वर्णः अस्ति तत् सर्वं तत्र मेलनं करणीयं। तस्य नाम एक्स् वाय् इति अहं दर्शयामि। गतसमये अस्माभिः दृष्टं ख इत्यारभ्य र पर्यन्तं खर् इति भवति, परन्तु र एषः इत् वर्णः अस्ति इति कारणात् तस्य गणना न भवति। केवलं ख फ छ ठ थ च ट त व न, च ट त क प श ष स एतेषां वर्णानां समुदायः अस्ति, तस्य नाम खर् प्रत्याहारः। इदानीं भवन्तः प्रष्टुमिच्छ अर्हन्ति यत् केवलं माहेश्वरसूत्रेषु एव इत्वर्णाः भवन्ति वा, अन्यत्र न भवन्ति वा? तर्हि इत्वर्णस्य विषये किमपि अधिकम् अहं वक्तुम् इच्छामि। इत्वर्णाः कुत्र भवन्ति? इत्वर्णाः माहेश्वरसूत्रेषु भवन्ति, अष्टाध्याय्याम् अपि भवन्ति, धातुपाठे भवन्ति, प्रत्ययेषु भवन्ति, आदेशेषु भवन्ति, आगमेषु भवन्ति, लकारेषु भवन्ति। यथा अस्माभिः पूर्वं लट् लकारः, लोट् लकारः, लिङ् लकारः, विधिलिङ् लकारः, लृट् लकारः एते सर्व श्रुतं खलु? तत्र यत् ट अस्ति लट्, तत्र ट इत्वर्णः अस्ति। अनन्तरं यस्मिन् शब्दे इत्वर्णः अस्ति तस्य नाम कथं भवति? टित् इति। टित् इत्युक्ते लट् लट् एषः शब्दः टित् अस्ति, इत्युक्ते तत्र ट टकारः इत् वर्णः अस्ति। तथैव सुप् इति शब्दे पकारः इत् वर्णः अस्ति, अतः एतस्य नामना निर्देशः पित् इति। अनन्तरं केषुचित् शब्देषु ईकारः एव ह्रस्व इकारः पित् अस्ति, इत् संज्ञकः अस्ति। तत्र इत् वक्तुं न शक्यते इति कारणात् इदित् इति तस्य नाम। इदित् इत्युक्ते तत्र केवलं ह्रस्व इ वर्णः इत् अस्ति। उदाहरणार्थं वदि इति धातुः अस्ति, वयं सर्वे यत् वन्दधातु आत्मनेपदी स्मरामः खलु, वन्दे वन्दा वन्दते वन्देते वन्दन्ते, तस्य मूलरूपमस्ति वदि। तत्र ईकारः अस्ति इत् वर्णः, केवलं वद इति अवशिष्यते। अनन्तरं तत्र नकारः आगच्छति पुनः आगमरूपेण, तत् वन्दधातु इति वयं सर्वे स्मरामः। अत्र शङ्का भवति, यदि एकस्मिन् शब्दे अनेके इत्वर्णाः भवितुम् अर्हन्ति वा? अर्हन्ति, शक्यन्ते। एकस्मिन् शब्दे अनेके इत्वर्णाः भवितुं शक्यन्ते। उदाहरणार्थम् अहम् अग्रे एकः शब्दः अस्ति ङसि। अहं तत्र अस्माकम् अभ्यासे अस्ति। अत्र किं भवति?
ङकारः अस्ति सः रक्तवर्णेन दर्शितः, सः इत्वर्णः। अनन्तरम् अन्तिमं यत् अक्षरमस्ति इ तदपि इत्वर्णः। अतः एषः शब्दः ङसि इति शब्दः ङित् अपि अस्ति इदित् अपि अस्ति। किमित्युक्ते इ वर्णः अपि इत् वर्णः, ङकारः अपि इत् वर्णः। केचन शब्दाः प्रायः 3-4 अपि इत् वर्णः भवितुम् अर्हन्ति शब्देषु। अनन्तरम् इत् शब्दानाम् इत् वर्णानां प्रयोजनं किमस्ति? प्रथमं तु माहेश्वरसूत्रेषु प्रत्याहारनिर्माणं। यथा वयं कोऽपि एकः कृष्णवर्णः स्वीकृत्य अनन्तरं रक्तवर्णेन सह संयुज्य अनन्तरं तेषां मध्ये ये वर्णाः आगच्छन्ति तेषां सर्वेषां लेखनं कुर्मः, तस्य एतद् भवति। अनन्तरं किं भवति, इत्वर्णः प्रक्रियादशायां लुप्यन्ते इत्युक्ते तेषाम् अदर्शनं भवति। ते केवलं तत्र सन्ति परन्तु न दृश्यन्ते। इदानीं तेषाम् उपयोगः कः इत्युक्ते अहमेकम् उदाहरणं ददामि। यथा वयम् आपणतः किमपि वस्तुं क्रीणामः तर्हि कोऽपि वस्तु अस्ति चेत् तत्र पैकिंग इति अस्ति खलु, तत्र पैकिंग उपरि किमपि लिखितमस्ति, एतद् औषधं कियत् पर्यन्तं तस्य प्रभावः भवति, अनन्तरं तत् क्षिप्तव्यं, एक्सपायरी डेट, MRP, अनन्तरं तत् कदा स्वीकरणीयं, प्रातः स्वीकरणीयं वा रात्रौ स्वीकरणीयं, किमपि लिखितमस्ति खलु पैकिंग उपरि। परन्तु वयं पैकिंग न स्वीकुर्मः, गृहम् आगत्य वयं पैकिंग त्यजामः, केवलम् औषधमेव वयं स्वीकुर्मः। तथैव अथवा अन्यत् किमपि वस्तु अस्ति चेत् तत्रापि पैकिंग उपरि लिखितमस्ति किमपि, तत्सर्वं पैकिंग तु निष्कासितव्यमेव। तथैव इत्वर्णाः सर्वे निष्कासितव्याः, परन्तु तत्र यथा पैकिंग उपरि किमपि लिखितमस्ति तथैव इत्वर्णः काश्चन विशिष्टसूचनाः ददति। अत्र मया एकम् उदाहरणं दत्तमस्ति। अनुदात्तङित् आत्मनेपदम् इति एकं सूत्रमस्ति अष्टाध्याय्याम्। अत्र अनुदात्त इत्युक्ते किमस्ति, तत् त्यजतु, केवलं ङित् एतत् स्वीकरोतु। इत्युक्ते यत्र यस्मिन् धातौ ङकारः इत् वर्णः अस्ति, यथा ङसि अत्र ङकारः इत् अस्ति, एषः शब्दः, अतः एषः शब्दः ङित् अस्ति। तथैव धातुपाठे केचन धातवः ङिताः सन्ति, ते सर्वे धातवः आत्मनेपदी भवन्ति। तस्य ङ वर्णस्य तत्र निर्देशः। तथैव एकम् अन्यत् सूत्रमस्ति, टित आत्मनेपदं त्यजेत्। अस्य अर्थः त्यजतु, किमपि भवेत्, परन्तु अत्र टित् अस्ति इत्युक्ते यत्र ट वर्णः इत् अस्ति, यथा लट् लकारे ट वर्णः इत् अस्ति, अतः लट् लकारः टित् अस्ति। तत्र किमपि कार्यं करणीयं, तत् कार्यं तत् इत् वर्णेन निर्दिश्यते। एषः एतस्य इत् वर्णस्य उपयोगः। अनन्तरम् इदानीं वयं सुप्रत्ययानां विषये परिशीलयामः। मया अत्र प्रत्ययाः लिखिताः सन्ति। सु इत्युक्ते सकारः अस्ति, अनन्तरम् उकारः इत् वर्णः, अनन्तरम् ओट्, अत्र क्षम्यताम्, औट्, अत्र औकारः
प्रत्ययः अस्ति टकारः इत्वर्णः। टा इत्युक्ते टकारः इत्वर्णः आकारः एव अवशिष्यते। एवम् अत्र गतवर्षे भवन्तः सर्वे एतत् पठितवन्तः। एते ये प्रत्ययाः सन्ति ते एतेभ्यः प्रत्ययेभ्यः एव किम् इत् वर्णान् परित्यज्य अत्र लिखितमस्ति। एते एव प्रत्ययाः अत्र यदि भवन्तः निष्कासयन्ति इत् वर्णान् तस्य उपयोग किं परिवर्तनम् अत्र भवति। केवलं प्रथमः प्रत्ययः अस्ति सकारः, तस्याम् अत्र एक्स् लिखितमस्ति। तत् कथं भवति तत् अग्रे पश्यामः। इदानीं तस्य चर्चा मास्तु। अत्रापि लेखनीयं खलु। एकः उपयोगः तु तत्र प्रक्रियादशायां काश्चन सूचना ददति। अनन्तरं प्रत्याहार निर्माणे अत्र प्रथमः प्रत्ययः अस्ति सु, अन्तिमः प्रत्ययः अस्ति सुप्। अत्र प्रथमप्रत्ययस्य सु इति अक्षरं स्वीकृत्य अन्तिमप्रत्ययस्य पकारं स्वीकृत्य सुप् इति प्रत्याहारः भवति। एतस्मिन् प्रत्याहारे सर्वे विभक्तिप्रत्ययाः आगच्छन्ति। तर्हि तस्य सुप् इति नाम। अनन्तरं तिङ् प्रत्ययेषु प्रथमः प्रत्ययः अस्ति तिप्, परन्तु अत्र पकारः इत् वर्णः तस्य लोपः भवति। अतः वयं वदामः खलु पठति, पठतः, पठन्ति, तत्र पकारस्य लोपः भवति। पठसि, पठामि। अनन्तरम् अन्तिमः प्रत्ययः अस्ति महिन्। तत्र प्रथमप्रत्ययस्य प्रथमम् अक्षरमस्ति ति, अन्तिमप्रत्ययस्य अन्तिमम् वर्णः अस्ति ङ्। तर्हि प्रत्याहारः भवति तिङ्। तिङ् प्रत्याहारे सर्वे विभक्ति किं क्रियापदानां प्रत्ययः। एतेषामपि नाम विभक्तिप्रत्ययः, परन्तु भवन्तः न जानन्ति, चिन्ता मास्तु। तिङ् तिङ् यस्य अन्ते अस्ति सः तिङ् अन्तः, अतः तिङ् अन्तः इत्युक्ते क्रियापदं। तथैव सुप् यस्य अन्ते अस्ति तत् पदं सुबन्तम् इत्युक्ते वाट् एवर् वि क्रियेट् रामेण, रामाभ्यां, रामस्य तत् सुबन्तं पदम्। एतद् अस्माभिः गतसप्ताहपर्यन्तं पठितम्। अग्रे किं भवति, वर्णानाम् उच्चारस्थानानि। एतत् पुस्तके नास्ति, अहं प्रेषयिष्यामि। अत्र लिखितमस्ति नासिका मूर्धा, तालु ओष्ठौ दन्तः, जिह्वामूलं कण्ठः। अत्र सूत्रं किमस्ति, क्षम्यताम्, अकुह विसर्जनीयानां कण्ठः इत्युक्ते अकारः। अकारः इत्युक्ते यथा मया उक्तम्, अकारः, आकारः, प्लुत आकारः अपि, तेषां सर्वेषां कृते एकम् एव अक्षरमस्ति अकार। कु इत्युक्ते क ख ग घ ङ, ह हकारः। अनन्तरं विसर्जनीय इत्युक्ते विसर्गः। अकारः कवर्गव्यञ्जनानि, हकारः, अनन्तरं विसर्गः। एतेषां सर्वेषाम् उच्चारस्थानं कण्ठः। अकुह विसर्जनीयानां कण्ठः। ईचुयशानां तालुः इत्युक्ते ईकारः
चु इत्युक्ते च छ ज झ ञ तथा य यकारः अनन्तरं श ई च वर्गवर्णी व्यञ्जनानि यकारः शकारः एतेषाम् उच्चारस्थानं तालु तथैव ऋटु रषाणां मूर्धा लतु लसानां दन्तः उपध्मानीयानाम् ओष्ठौ अहम् उक्तवान् उपध्मानीयं किम् अस्ति इति यमङणनानां नासिका च किमित्युक्ते च यथा अकुह विसर्जन क वर्गे क ख ग घ ङ अपि अस्ति अत्रापि ङ अस्ति तर्हि कण्ठः नासिका च द्वौ मिलित्वा तस्य उच्चारणं भवति अतः अत्र चकारः लिखितः अस्ति यमङणनानां नासिका च एदैतौ कण्ठतालु अत्र पदविभज्य लिखितमस्ति एत ऐतोः कण्ठतालुः कण्ठः च तालु च ओत् औतोः कण्ठ कण्ठोष्ठं वकारस्य दन्तोष्ठं जिह्वामूल्यस्य जिह्वामूलं नासिका अनुस्वारस्य उच्चारणं केवलं नासिका न अन्यत् किमपि स्थानम् एतत् पुस्तके नास्ति अहं प्रेषयिष्यामि भवतां कृते तत् लाभाय भवति तर्हि अहम् एकं गृहकार्यं ददामि तत्र किं करणीयं भवद्भिः अत्र अहं प्रत्याहाराणां नामानि लिखितानि मया अण् अक् इक् यण् तेषु प्रत्याहारेषु प्रत्येकस्मिन् प्रत्याहारे के वर्णाः आगच्छन्ति कृपया भवन्तः एव लिखन्तु अनन्तरं कस्यचित् प्रत्याहारस्य वैशिष्ट्यं भवन्तः पश्यन्ति चेत् तदपि लिखतु आहत्य किं भवति संस्कृतव्याकरणे आहत्य 44 प्रत्याहाराः सन्ति 44 मया केवलमत्र 16 प्रत्ययाः एव अत्र लिखिताः तेषु एते त्रयः 14 15 16 एते माहेश्वरसूत्रेषु न सन्ति सुबन्तेषु तथा तिङन्तेषु सन्ति प्रथमतः 13 पर्यन्तं माहेश्वरसूत्रेषु सन्ति कृपया पश्यन्तु तत्र माहेश्वरसूत्रान् दृष्ट्वा तद् भवन्तः लेखितुं शक्नुवन्ति अनन्तरम् एतत् कर्तुम् इच्छन्ति चेत् कुर्वन्तु अत्र उच्चारणस्थानानां तत् सूत्रं लिखितमस्ति तत्र स्थानं किं तत्र उच्चार्यमाणाः वर्णाः के सन्ति तत् भवन्तः लिखन्तु अत्र एतत् केवलं भवताम् अभ्यासार्थमेव not for submission okay for your own study and this one okay एतत् पर्यन्तम् अस्माभिः केवलं पीठिका दृष्टा इदानीम् अस्माकं यः पाठ्यविषयः अस्ति सन्धि तस्य विषये किञ्चित् जानीमः इदानीम् अहं कुत्र गच्छामि अस्तु स्वरसन्धि संक्षेपः मया अत्र ये वर्णाः लिखिताः सन्ति अ आ इ ई उ ऊ ऋ ऋ लृ ए ऐ ओ औ मया अत्र विभागः कृतः अस्ति अ आ अत्र ये प्लुतः वर्णाः सन्ति मया तत्र अत्र न लिखितः किमित्युक्ते अत्र स्थानं नास्ति परन्तु अ आ इत्युक्ते अ आ तदपि अस्ति
अत्र विभागः कृतः मया अ आ इत्युक्ते ए, इ ई उ ऊ ऋ ऋ लृ इत्युक्ते बि, ए ऐ ओ औ इत्युक्ते सी। तर्हि एतस्य उपयोगः भवन्तः अग्रे जानीयुः। प्रथमः सन्धिः अस्ति सवर्णदीर्घः सन्धि। पूर्ववर्णः अ आ, परवर्णः अ आ इत्युक्ते परिणामः भवति आकारः दि। एते भवन्तः सर्वे जानन्ति। इ ई इ इ इ उ उ उ उ तत् सर्वं भवद्भिः ज्ञातमेव स्यात् पूर्वम्। अन्तिमं यदस्ति ह्रस्वऋकारः, दीर्घऋकारः तथा लकारः। किमपि कारणेन लकारः ऋकारस्य सवर्णः इति स्वीकृतः वैयाकरणैः। अत्र पश्यतु, इ ई सवर्णौ, ऋ ऋ सवर्णौ, अ आ सम्पन्न लुकार लक् यत् अस्ति तस्य उच्चारणस्थानमपि भिन्नं, परन्तु तत् केनचित् कारणेन ऋ तथा ऋ एताभ्यां सवर्णः इति स्वीक्रियते। ए ऐ तु सवर्णौ न स्तः, तथा ओ औ अपि सवर्णौ न स्तः। Okay? A and I are not savarnas, O au are not savarnas, but I'm putting them in group C. Okay? So अत्र सवर्ण दीर्घः सन्धि। तस्य उदाहरणानि अहं दर्शयामि। यथा अत्र लिखितम् एतस्यैव तत्र उपयोगः अस्ति। अ आ पूर्वः, परः अ आ इत्युक्ते चत्वारः किं चत्वारि कार्याणि भवितुम् अर्हन्ति। पूर्वम् अ अ, परः अ आ, अनन्तरं पूर्वः आ आ, परः अ आ। अत्र उदाहरणानि दर्शितानि। परमार्थः हिम आलयः हिमालयः, महा अर्णवः महार्णवः, महा आत्मा महात्मा। अत्र यत् लिखितमस्ति पूर्ववर्णः अकारः, परवर्णः अपि अकारः। अत्र पूर्ववर्णः अकारः, परवर्णः आकारः, तत्सर्वम्। अत्र मया कानिचित् गीता पुस्तकात् कानिचित् उदाहरणानि दर्शितानि, तत् अहम् अत्र लिखामि। तत्र पश्यत् स्थितान् पार्थ पितॄनथ पितरः पितामहान् तथा। तत्र अपश्यत् इत्युक्ते तत्र अपश्यत्, नासं न आसं, तथापि तथा अपि, परयाविष्टा परया आविष्टा। अत्र 1.26 मीन्स् चैप्टर 1 श्लोका नंबर 26। तथैव सर्वेषां किं सन्धीनां मया गीतायाम् उदाहरणानि न दृष्टानि। यदि भवन्तः पश्यन्ति चेत् तत्र लिखन्तु। अत्र इ ई रवि इन्द्रः रवीन्द्रः, कवि ईश्वरः कवीश्वरः, मही इन्द्रः महीन्द्रः, मही ईशः महीशः। अनन्तरम् उ उ उ भानु उदयः भानुदयः। एतस्य उदाहरणं मया न दृष्टं, प्रायः यदि प्राप्यते चेत् अहं लेखिष्यामि, अत्र लिखित्वा प्रेषयिष्यामि। वधू ऊर्मी वधूर्मी। अनन्तरम् अत्रापि उदाहरणानि मया न दृष्टानि, परन्तु नियमः अत्र लिख्यन्ते। ऋ ऋ पितृऋणं पितॄणां। तथैव अहं यथा पूर्वम् उक्तवान्,
ल यत् वर्णः अस्ति यः तस्य ऋकारेण सह सावर्ण्यं चिन्तितमस्ति, अतः होतृलकारः होतृकारः इति तत्र वैयाकरणैः स्वीकृतं। मम तत्र कोऽपि एतत् नास्ति। एतत् सर्वं सवर्णदीर्घसन्धिः। अन्यः सन्धिः अस्ति, द्वितीयः सन्धिः गुणसन्धिः इति। गुण इति किं भवन्तः जानन्ति वा? कोऽपि जानाति वा? गुणः इत्युक्ते किम्? न जानन्ति? न, गुणः इत्युक्ते पश्यतु, गुणः इति शब्दस्य लोके अर्थः लोके अर्थः अस्ति सद्गुणः, दुर्गुणः। किन्तु व्याकरणशास्त्रे गुणः इत्युक्ते अ ए ओ तावदेव। ग्रूप्, यथा अस्माभिः प्रत्याहारः दृष्टः खलु, अत्र प्रत्याहारः कर्तुं न शक्यते। माहेश्वरसूत्रेषु अ ए ओ एतेषां भिन्नः गणः करणीयः। तत्र माहेश्वरसूत्राभ्यां प्रयुज्य न कर्तुं शक्नुमः इति। अतः पाणिनिना महर्षिणा एतस्य अन्यत् नाम दत्तं गुणः इत्युक्ते, तावदेव। तर्हि गुणसन्धि इत्युक्ते किं? यत्र परिणामः एतेषु एकः वर्णः भवति, तावदेव। अ ए ओ इति एतेषु एकः वर्णः परिणामरूपेण आगच्छति। तर्हि किं भवति? यथा मया उक्तं, पूर्ववर्णः अस्ति ए। ए इत्युक्ते ए ग्रूप्। ए ग्रूप् इत्युक्ते अ आ प्लुतः। परवर्णः अस्ति, यस्, परवर्णः अस्ति बी ग्रूप्तः। किमपि भवितुमर्हति, इ ई उ ऊ रु रु एण्ड् ल। तत्र परिणामः भवति इ अथवा इ अस्ति चेत् एकारः, उ अथवा दीर्घ उ अस्ति चेत् ओकारः, पूर्वमहम् मया उक्तं यत् केवलम् ए ओ तथा अ, परन्तु अत्र अर् अपि दृश्यते खलु। तस्य कोऽपि नियमः अस्ति। ऋकारात् परं यदि अकारः आगच्छति अथवा ईकारः आगच्छति, तस्मात् परं रकारः अवश्यं लेखनीयः। रकारः अथवा अस्ति चेत् लकारः अपि। अत्र ऋकारः अस्ति चेत् अर्, दीर्घऋकारः अस्ति चेत् अर्, अस्ति चेत् अल्। एषः परिणामः। तर्हि उदाहरणं पश्यामः। उदाहरणानि: पूर्ववर्णः, परवर्णः अ इ आ ई, देव प्लस इंद्र देवेन्द्रः, गण प्लस ईशः गणेशः, महा प्लस इन्द्रः महेन्द्रः, महा प्लस ईशः महेशः। अत्र गीता पुस्तकात् नेमे इत्युक्ते न इमे, महेश्वासः, महा ईश्वासः। अ उ तस्य परिणामः भवति ओकारः, सूर्य उदयः सूर्योदयः। पाद ऊन पादोन, पादोन नववादनं, पादोन अष्टवादनम्। इदानीं समयः अस्ति पादोन अष्टवादनं। महा उत्सवः महोत्सवः। एतस्य उदाहरणं मया न दृष्टं। यदि अहं पश्यामि चेत् लेखिष्यामि अत्र। तथैव अ प्लस रु इस् अर्, सप्त प्लस ऋषि सप्तर्षि। दीर्घऋकारस्य उदाहरणं मया न दृष्टं।
आ प्लस रु महाऋषि महर्षि. अनन्तरम् अ प्लस आ ल अल् तव लकारः तवल्कारः. एतत् कृष्णस्य विषये उक्तमस्ति. तवल्कारः महाल्कारः महल्कारः. ओन्ली दट् ल वर्णः बहु तस्य उदाहरणानि बहु न्यून, वेरी लेस् एक्साम्पल्स्. अनन्तरं तत्र सप्तर्षि अ ऋ अत्र पुरुषऋषभ. अनन्तरम् अ प्लस आ प्लस उ ओ पुरा उवाच पुरोवाच बृहस्पति समथिंग लाइक दैट. चोपपन्नं च उपपन्नम्. एतस्य उपयोगः भवन्तः सर्वे अग्रे करिष्यन्ति. यदा भवन्तः अग्रिम गीताप्रवेशस्य द्वितीयभागे यदा साक्षात् गीतां पठन्ति खलु, तत्र श्लोके ये यानि पदानि सन्ति तेषां सर्वेषां पदविच्छेदः करणीयः. तत्र एतस्य उपयोगः भवति. तर्हि महोदय तवल्कारः महल्कारः इत्युक्ते किं? तवल्कारः इत्युक्ते किं? लकारः इत्युक्ते कृष्णस्य आकृति. कृष्णस्य यत् मुरलीधरः कृष्णः अस्ति खलु, यदा तिष्ठति तस्य यत् how he stands, no, how he stands, one leg straight and other leg slightly crooked, that it is called lakara. Okay, so that is what I read somewhere. So Tavalkara and Mahalakara. But what is the actual meaning? I have not come across any word as such. This is given in the books of grammar. That's all. That beyond that, I have not come across any shloka or this one. If you come across, kindly let me know. महोदय, हाँ. दीर्घ उकारः महोर्मि, महा प्लस ऊर्मि, उर्मिः भवितुं शक्यते वा? महा प्लस ऊर्मि, महोर्मि. हाँ, महा प्लस ऊर्मि. हाँ, करेक्ट. वेरी गुड. आई विल राइट डाउन दैट. एक प्लस ऊनविंशति, एकोनविंशति. परन्तु तत् दीर्घ अस्ति वा ह्रस्वः अस्ति उकारः? दीर्घ वा? अस्तु, अतः महोर्मि लिखामि. महा प्लस ऊर्मि. उत्तमं. धन्यवादः. तर्हि अस्माभिः अद्य किञ्चित् पुनरावर्तनं कृत्वा किं सवर्णदीर्घः सन्धिः दृष्टः, गुणसन्धिः अपि दृष्टः, तयोः उदाहरणानि अपि अस्माभिः दृष्टानि. तर्हि इदानीं भवन्तः सर्वे पाठं पठन्तु. प्रथमं पाठम् अग्रिमसप्ताहे पुनर्मिलामः. इदानीं कोऽपि सन्देहः अस्ति चेत् पृच्छन्तु. महोदय, प्लुतस्य कुत्र उपयोगं भवति? प्लुतस्य उपयोगः किं, यदा आह्वयामः, when we call out somebody, na, हे राम,
संबोधने भवति तथा अन्येपि उपयोगाः सन्ति, परन्तु अस्माकं कृते केवलं संबोधनमेव उपयुक्तम्। तत्र एक प्लुतप्रकरणमस्ति अष्टाध्याय्यां। तत्र किं भवति, कोऽपि शिष्यः बहिस्तात् आगच्छति, अनन्तरं गुरोः वन्दनं करोति। गुरो अहं देवदत्ता इति नमामि, गुरु अहं देवदत्ता इति वदति। तदा तस्मिन् समये गुरु वदति आयुष्मान् भव देवदत्त, समथिङ्ग् लैक् देट्। तदा यदि गुरु व्याकरणज्ञः अस्ति तर्हि तेन वक्तव्यम् आयुष्मान् भव देवदत्ता, something like that. If the guru does not say like that, then that guru is useless, something like that. Okay, there are some rules where Pluto Varna is to be used and where it is not to be used. There is a big chapter in Ashtadhyaya itself, but that not for us. Okay. अस्तु, तर्हि पृच्छन्तु। इतोपि प्रायः 5 निमेषाः सन्ति। उपरि तत् टु टु चु इति अस्ति। किमर्थं च च ट वदति लिखति चेत् पर्याप्तम् आसीत्। न अहं तत् उद्घाटयामि। एतद् वा कूचु टु पु एतद्विषये अत्र उपरि अहम् अन्ये न शृणोमि महोदय, किञ्चित् उच्चैः वदतु। अन्यभागे अहं दृष्टवान्, भवान् तत्रैव कु चु टु तथैव अस्ति। किमर्थं तत् कावर्ग चेत् कार लिखति चेत् पर्याप्तं खलु इति अहं चिन्तयामि। सूत्रेषु किं ट वर्गः इति वक्तुं न शक्नुमः खलु। केवलं टु इत्युक्ते ट वर्गस्य ग्रहणं भवति, तावदेव। यत्र यत्र अष्टाध्याय्यां सूत्रे टु इति लिखितमस्ति तस्य अर्थः ट वर्गीयव्यञ्जनानि, अथवा यत्र पु इति लिखितमस्ति प फ ब भ म एतेषां सर्वेषां ग्रहणं भवति इति तस्य अर्थः, तावदेव। अग्रे वयं यदा गच्छामः तस्मिन् समये अधिकं स्पष्टं भविष्यति। इदानीम् अस्मिन् समये तु एतदेव स्वीकुर्वन्तु यत् कु इत्युक्ते क ख ग घ ङ, चु इत्युक्ते च छ ज झ ञ, तथैव सर्वेषामपि। अस्तु महोदय, धन्यवादः। अस्तु, प्रायः अद्य अधिकम् अभवत् वा? न महोदय, इंट्रेस्टिंग एव, अर्थपूर्णमस्ति, रसप्रदम् एव। न, यदि जामिताः भवन्ति चेत् मध्ये स्थगयन्तु माम्। If you get bored in between, please stop me in between. Okay, I don't mind. महोदय, इत् प्रयोगम् अस्य उदाहरणं ज्ञातुम् इच्छामि। कृपया मोबाइल भवत्याः मुखस्य समीपे धरतु। इत् प्रयोगस्य उदाहरणं अहम् उक्तवान् खलु, हे कृष्ण अत्र आगच्छ। When you call somebody, the last vowel is prolonged, so that if that person is standing at a distance,
He will hear properly. That is the only thing. न महोदय महोदय आदौ इत् इत् It varnasya. Oh, इत् वर्णः किञ्चित् भ्रामयामि okay, महोदय. okay, okay. Aham Shrutavan Plut. Okay. It varnasya upayoga. Astu. Okay. Now there are. Okay, I'll switch over to English for your understanding. There are two types. One is to make a pratyahara, and for making pratyahara, only these 14 sutras are used. Okay. And in this, you can have a exercise on your own. How many pratyaharas we can make? You take one black letter and one red letter and count all the letters in between. I mean, write down like that. In this first sutra, you will get three, starting with three. I mean, then red letter can be na, ka, nga, cha, ta, la, sarina, ma, all this 14. So with itself you will get 14 pratyaharas. Okay, like an pratyahara will be I, U. If I take ak, I, U, ru, ka, then I take ang, I, U, ru, a, o. If I take ach, I, U, ru, a, o, I, au. Okay. If I take at, I, U, ru, a, o, I, au, ha, ya, va, ra. Okay. Like that, with itself, you get 14. Then with E, you will get 14. With U, you will get 14. Okay. With R, you will get only 13 because that nakara that is gone. So you can take only the forward this one. Na? So with Ru 13, L 13, with A 12, O 12, I 11, Au 11, like that. So if you count, it goes more than 300 or 400, something like that. But in grammar, only 44 of them are used. Okay, for others are not used. This is one. And the use of pratyahara is you can apply vibhakti pratyayas. Okay, if I say, okay, I will give one example which we are just now done. Okay, let us say ak means what will happen? What are the varnas in ak? I, U, ru, ru. Okay, now, so I'll put here, I'll take the other one, Sandhi, okay. So, ak. So, apply Shashti Vibhakti Pratyaya. This is a, what is Shashti Vibhakti Pratyaya? Jananti va? Darshayami. Okay. Ngas, ngas. No. That is the original form. The final form, aha. Aha. So what will happen? Ak plus Shashti Vibhakti, akaha. Okay. Akaha savarne. Savarna means I have already given here the definition of savarna. A are savarna, E is savarna. Okay. So akaha means now Shashti Vibhakti of this akaha. Savarna means after that if any savarna comes, becomes dirgha. This is sutra. Akaha savarne dirgha. This is a Ashtadhyayi Sutram. Okay, means if there is a akvarnaha, its change will be, the vikara will be dirgha if there is a savarna after it. This is what we have shown here in the table. But this table is such a long, if you want to give
each and every one, that if the Purva Varna is Akaraha, Paravarna is Akaraha, the Parinama will be Akaraha. Second, if the Purva Varna is Akaraha, Paravarna is Api Akaraha, Parinama is Akaraha. Like that, how many? This 4, 4, 8, this 4, 12, and this is 9. 21 sentences will be there. Here, in just one sentence, Panini summarizes everything. That is the use of Pratyahara. Okay, this is one. That use that Pratyahara as a Halanta Shabda, apply Vibhakti Pratyaya and form the sutras. That is what Panini has done. Okay. Always we have to use Sashti Vibhakti only, Mohdaya. No. There are other Vibhaktis also. Don't worry. Here, since I have taken the Savarna Dirgha Sandhi, I gave you the sutra. Okay. There are 4,000 sutras in Ashtadhyayi, but all are not having this one, Vidhi Sutra. I mean, they don't depict what is to be done. There are some other sutras also, so don't worry. Okay. Or, as I said here, that where is that? Here I gave Anudattangit Atmanepad. Sorry. So one use of the Itvarnanam Prayojanam is to make a Pratyahara. And what for Pratyahara are used? To make the rules simplified. I mean, short, because the Sutra Lakshanam, okay, what is one of the Sutra Lakshanam is Alpaksharam. The Sutra should be it should have as minimum number of letters as possible. That is it. So Panini has used this trick. Then secondly is in the, like as I said, the words what we use in the language Sanskrit, they should be either Subantas or Tingantas. No other this one. Avyayas are there, but avyayas are considered as Subantas only. The Supratyaya is added and then deleted for some reason. Okay. But all said and done, except Subantas and Tingantas, you are not supposed to use, like Dhatu, that Bhu Dhatu will not be used anywhere. You will not see standalone Bhu. Either it will be in Samasa or in or with the, I mean, Subanta or Tinganta. Okay. Either Bhavati or Bhu means Swayambhu or like that. Okay. Similarly, what do you say? That Tadit. Okay, that Halanta Shabda. It will not be used in its own original form. It has to be added either Supratyaya if it is a Pratipadikam or a Ting Pratyaya if it is a Dhatu. Otherwise that. Now, to begin with this Pratipadikam or Dhatu and ending in the formal Subanta or Tinganta, there is a Prakriya, process. Like what we do in the kitchen, you take a lot of ingredients and then keeps on mixing as per the procedure laid down in the recipe book. That kind of thing is there. And final product is Subanta or Tinganta. That process, when you proceed from step 1 to the last step, there are certain what you say sutras, but in that sutras, some as I said, on the packing we get some information in the product that we buy anything from the market, the packing contains some information. Either what is the date of manufacture, what is the expiry date, what is the MRP, what are the taxes, and where it is made in India, made in China or anything else, or made in Switzerland, something like that. So like that, there are so many information on the packing, but that packing we just throw. We just use that information. Like that, the Itvarna, they carry some information with them that is right for our purpose, is not needed. But
be informed that the it varna, they carry some information with them which is to be used during the derivation of the word. Like Ramena. Why should it be Ramena? Because the that supratyaya is here ta. Tritiya ekvachan pratyaya is ta. And for halanta shabda, you remove the it varna ta and it becomes a. So for halanta shabda, we get a. But why for Rama it becomes Ramena? There are some rules. And those rules, when you go down from step 1 to last step, you will come across some itvarnas and they will dictate what should be done. Okay, with this one. That is the use. Have I made myself clear, madam? Mahodaya. They are basically basic formulas from which we derive sub formulas, right? As of now, Yeah, that only I'm able to yeah, understand. basic formulae are there. From there, during the process, like here, ngit, if any dhatu is having na as its it varna, in the, okay, I'll give another one. Okay, here itself I'll write down. What is the dhatu for to do? In English, we say do. What is the dhatu for that? Kru. Kru. Okay, Kru. and dhatu in dhatu patha, if you see, it is given as this do, okay, sorry, Krunkarane. it is a do. Have you heard this one, Bhajagovindam? Dukrunkarane. Bhajagovindam. Hmm? By M.S. Subbalakshmi. There it is. Nahi nahi rakshati dukroi karane. Dukrunkarane. So the Samprapte dhatu itself is dukroi karane. Okay. In dhatu patha, it is this. Dukroi karane means this is the dhatu, but our useful form is only kru. Okay. So this ya is a it varna. Okay. Do is also it varna. Only useful form is kru. And we always say kru, karoti, krutaha, kurvanti, or krute, kurvate, kurvate, all that. This yakar, when it is there in the dhatu, it indicates that the dhatu is ubhaypadi. It can be either parasmapadi or atmanepadi. The this is the indication. Okay. So when you derive the form, this yakar in the original dhatu form, it gives an indication that this dhatu is ubhaypadi. After that, like the packing we throw and we carry on with the product, like that we carry on with the process of this. Okay. So Astu nahi nahi Mahodaya. rakshati dukroi karne is what Shankaracharya ji has said in this one Bhajagovindam. That is the meaning of the dhatu in the dhatu patha itself is dukroi karne. So do would be idit akshara in this Mahodaya. Huh? Do in this word would be idit akshara, is it? There are two, the entire d plus u, d, see, d, okay, and u is equal to do. This entire do is a it varna. You can call it one letter or two. Not idit, is it? It's still a itvarna. It is called dvit. Do plus it, dvit. And simultaneously it also, because this yakara is also it, it varna. So the dukroi karane dhatu is dvit as well as it.
So there are two purposes of Itvarnas. Basically, one is Pratyahara and Nivaranam from the Maheshwara Sutra. That is one. And what is the use of Pratyahara? To use it as a noun, apply Vibhakti Pratyas and use in the sutras. Second use of the Itvarnas is they carry some information with them regarding either, here I said na, dhatu, pratyaya, adesha, agama or lakara. In that it carries something, okay, some information. So that is the thing. Afterwards, once you know the information, you throw the packing and use the product. That is all. So in the actual thing, we use the dhatu kru only. Kru karoti. What is the purpose of do and yeah? It's for the higher level studies. Don't bother about that. And for you also at this level, I don't expect you to know each and every lesson, but being informed that there are some letters called itvarnas which are used for carrying some information into the sutra. That's all. And to form the pratyahara. Enough. That much is more than enough for you. अस्तु महोदय, धन्यवादः. Okay? Astu. Okay. इदानीं स्थगयामः वा? अस्तु? ओके, धन्यवादः. आम् महोदय. अस्तु. It was very interesting महोदय, धन्यवादः. ओके. इदानीं रेकार्डिङ्ग् स्थगयामि, परन्तु तत्पूर्वम् अहं शान्तिमन्त्रं वदामि. सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्. ॐ शान्ति शान्ति शान्तिः. धन्यवादः महोदय. धन्यवादः महोदय. धन्यवादः. राम राम. I will send the notes. I will send in the PDF form. धन्यवादः. धन्यवादः. नूतन संवत्सरस्य शुभाशयाः. सर्वेभ्यः उगादि पर्वणः शुभाशयाः. गुडी पाडवा. धन्यवादः. धन्यवादः. उगादि, गुडी पड़वा, बैसाखी, तमिल न्यू ईयर सर्वेषां. धन्यवादः महोदय. धन्यवादः. Thank you, sir. चिन्ता मास्तु.
काय तुला विचारायचं आहे का शायद मला? हॅलो